हरिः ओं श्री विष्णवे नमः। अथ श्री विष्णु सहस्रनाम स्तोत्रम्। ध्यानम्। शान्ताकारं भुजगशयनं पद्मनाभं सुरेशं विश्वाधारं गगनसदृशं मेघवर्णं शुभांगं लक्ष्मीकान्तं कमलनयनं योगिभिर्ध्यानगम्यं वन्दे विष्णुं भवभयहरं सर्वलोकैकनाथं। ॐ श्री परमात्मने नमः। श्री विष्णु सहस्रनाम स्तोत्रम्। यस्य स्मरणमात्रेण जन्म संसार बन्धनात् विमुच्यते नमस्तस्मै विष्णवे प्रभविष्णवे। नमः समस्तभूतानामादिभूताय भूभृते अनेकरूपरूपाय विष्णवे प्रभविष्णवे। वैशम्पायन उवाच श्रुत्वा धर्मान् शेषेण पावनानि च सर्वशः युधिष्ठिरः शान्तनवं पुनरेवाभ्यभाषत। युधिष्ठिर उवाच किमेकं दैवतं लोके किं वाप्येकं परायणं स्तुवन्तः कं कमरचन्दः प्राप्नुयोर्मानवः शुभम्। को धर्मः सर्वधर्माणां भवतः परमो मतः किं जपन्मुच्यते जन्तुर्जन्म संसारबन्धनात्। भीष्म उवाच जगत्प्रभुं देवदेवमनन्तं पुरुषोत्तमं स्तुवन्नाम सहस्रेण पुरुषः सततोत्थितः तमेव चार्चयन् नित्यं भक्त्या पुरुषमव्ययं ध्यायन् स्तुवन्नमस्यांश्च यजमानस्तमेव च। अनादिनिधनं विष्णुं सर्वलोकमहेश्वरं लोकाध्यक्षं स्तुवन् नित्यं सर्वदुःखातिको भवेत्। ब्रह्माण्यं सर्वधर्मज्ञं लोकानां कीर्तिवर्धनं लोकनाथं महद्भूतं सर्वभूतभवोद्भवम्। एष मे सर्वधर्माणां धर्मोऽधिकतमो मतः यद्भक्त्या पुण्डरीकाक्षं स्तवैरर्चेन्नरः सदा। परमं यो महत्तेजः परमं यो महत्तपः परमं यो महद्ब्रह्मा परमं यः परायणं पवित्राणां पवित्रं यो मङ्गलानां च मङ्गलं दैवतं देवतानां च भूतानां यो व्ययः पिता। यदः सर्वाणि भूतानि भवन्त्यादियुगागमे यस्मिंश्चाप्रलयं यान्ति पुनरेव युगच्छये तस्य लोकप्रधानस्य जगन्नाथस्य भूपते विष्णोर्नाम सहस्रं मे शृणु पापभयापहम्। यानि नामानि गौणानि विख्यातानि महात्मनः ऋषिभिः परिगीतानि तानि वक्ष्यामि भूतये। ॐ विष्णुं विष्णुर्वषट्कारो भूतभव्या भवत्प्रभो भूतकृत् भूतभृद्भावो भूतात्मा भूतभावनः भूतात्मा परमात्मा च मुक्तानां परमागतिः अव्ययः पुरुषः साक्षी क्षेत्रज्ञोऽक्षर एव च योगो योगविदां नेता प्रधानपुरुषेश्वरः नारसिंहः वपुः श्रीमान् केशवः पुरुषोत्तमः सर्वः शिवः स्थाणुर्भूतादिर्निधिरव्ययः सम्भवो भावनो भर्ता प्रभवः प्रभुरीश्वरः स्वयंभो शम्भुरादित्यः पुष्कराक्षो महास्वनः अनादिनिधिनो दाता विधाता धातुरुत्तमः अप्रमेयो ह्रसेकेशः पद्मनाभो मरप्रभो विश्वकर्मा मनुत्वष्टा स्थविष्टा स्थविरो ध्रुवः आग्रह्याः शाश्वतः कृष्णो लोहिताक्षः प्रतर्दनः प्रभूतस्त्रीकुब्धामा पवित्रं मङ्गलं परम्। ईशानः प्राणदः प्राणो ज्येष्ठा श्रेष्ठा प्रजापतिः हिरण्यगर्भो भूगर्भो माधवो मधुसूदनः ईश्वरो विक्रमे धन्वी मेधावी विक्रमः क्रमः अनुत्तमो दुराधर्षः कृतज्ञः कृतिरात्मवान् सुरेशः शरणं शर्म विस्मरेतः प्रजाभवः अहः संवत्सरो व्यालः
प्रत्ययः सर्वदर्शनः अजः सर्वेश्वरः सिद्धः सिद्धे सर्वादिरच्युतः वृषाकपीरमेयात्मा सर्वयोगा विनिःसृतः वसुर्वसुमनः सत्यः समात्मा संमितः समः अमोघः पुण्डरीकाक्षो वृषकर्मा वृषाकृतिः रुद्रो बहुशिरा वभ्रोर्विश्वयोनिः शुचिस्रवाः अमृतः शाश्वतः स्थाणुर्वरारोहो महातपाः सर्वगः सर्वविद्भानो विश्वगसेनो जनार्दनः वेदो वेदविदभ्यङ्गो वेदाङ्गो वेदवित्कविः लोकाध्यक्षः सुराध्यक्षो धर्माध्यक्षः कृताकृतः चतुरात्मा चतुर्ब्रूहश्चतुर्दष्टाश्चतुर्भुजः भ्राजिष्णुर्भोजनं भोक्ता सहिष्णुर्जगदादिजः अनघो विजयो जेता विश्वयोनिः पुनर्वसुः उपेन्द्रो वामनः प्रांशोर्मोघः शुचिरुर्जितः अतीन्द्रः सङ्ग्रहः सर्गो धृतात्मा नियमो यमः वेद्यो वैद्यः सदा योगी वीरः माधवो मधुः अतीन्द्रियो महामायो महोत्साहो महाबलः महाबुद्धिर्महावीर्यो महाशक्तिर्महाद्युतिः अनिर्देश्य वपुः श्रीमान् मेयात्मा महादृधिक् महेश्वासो महीभरत श्रीनिवासः सदां गतिः अनिरुद्धासुरानन्दो गोविन्दो गोविदाम्पतिः मरीचिर्दमनो हंसः सुवर्णो भुजगोत्तमः हिरण्यनाभः सुतवः पद्मनाभः प्रजापतिः आमृत्युः सर्वदृक्सिंहः सन्धाता सन्धिमास्थिरः अजो दुर्मर्षणः शास्ता विस्तृतात्मा सुरारिः गुरुर्गुर्तमो धाम सत्यः सत्यापराक्रमः निमिषो निमिषसहस्रग्वी वाचस्पतिरुदार्धे अग्रणीर्ग्रामणीः श्रीमान् न्यायो नेता समीरणः सहस्रमूर्धा विश्वात्मा सहस्राक्षा सहस्रवात् आवर्तनो निवृत्तात्मा संवृतः संप्रमर्दनः अह संवर्तको वह्निर्निलोर्धरणीधरः सुप्रसादः प्रसन्नात्मा विश्वदृग्विश्वभुग्विभुः सदकर्ता सत्कृतः साधुर्जन्योर्नारायणो नरः असंख्यो यो प्रमेयात्मा विशिष्टः सृष्टिकृच्छुभिः सिद्धार्थः सिद्धसङ्कल्पः सिद्धिदः सिद्धिसाधनः वृषाहि वृषभो विष्णुर्वृषपर्वा वृषोदरः वर्धनो वर्धमानश्च वियुक्तः श्रुतिसागरः सुभुजो दुर्धरो वाग्मी महेन्द्रो वसुदो वसुः नैकरूपो बृहद्रूपः शिविभ्यष्टा प्रकाशनः ओजस्तेजो धृतिधरः प्रकाशात्मा प्रतापनः रुद्धः स्पष्टाक्षरो मन्त्रश्चन्द्रासुरभास्करद्युतिः अमृतांशोद्भवो भानुः ससविन्दुः सुरेश्वरः औषधं जगतः सेतुः सत्यधर्मः पराक्रमः भूतभव्य भवन्नाथ पवनः पावनो नलः कामः कामकृत्कान्तः कामः कामप्रदः प्रभो युगादिकृद्योर्गावर्तो नैकमायो महासनः अदृश्यो व्यक्तरूपश्च सहस्रजिदनन्तजेत् इष्टो विशिष्टः शिष्टेष्टः शिखण्डेन हुसो वृषः क्रोधः क्रोधकृत्कर्ता विश्वबाहुर्महीधरः अच्युतः प्रतितः प्राणः प्राणदो वासवानुजः अपां निधिरधिष्ठानमप्रमत्तः प्रतिष्ठितः स्कन्दः स्कन्दधरो धुर्यो वरदा वायुवाहनः वासुदेवो बृहद्भानो राधिदेवः पुरन्दरः अशोकस्तारणस्तारः सौरः सौरिर्जनेश्वरः अनुकूलः सदावर्तः पद्मे पद्मनिभेक्षणः पद्मनाभोरविन्दाक्षः पद्मगर्भः शरीरभृत् महद्धिर्ऋद्धो वृद्धात्मा महोक्षो गरुडध्वजः अतुलः सरभो भीमः समयज्ञो हविर्हरिः सर्वलक्षणलक्षण्यो लक्ष्मीवानः समितिञ्जयः वृक्षरो लोहितो मार्गो हेतुर्दामोदरः सः महीधरो महाभागो वेगवानामितासनः उद्भवः चोबलो देवः श्रीगर्भः परमेश्वरः करलं कारणं कर्ता विकर्ता गहनो गुहां व्यवसायो व्यवस्थानः संस्थानः स्थानदो ध्रुवः परर्धि परम स्पष्टः तुष्टः पुष्टः शुभेक्षणः रामो विरामो विरजो मार्गो
नेयो नयो नयः वीरः शक्तिमतां श्रेष्ठो धर्मो धर्माभिदुत्तमः वैकुण्ठपुरुषः प्राणः प्राणदः प्रणवः प्रथो हिरण्यगर्भः शत्रुघ्नो व्याप्तो वायुररोक्षजः ऋतुः सुदर्शनः कालः परमेष्ठि परिग्रहः उग्रः संवत्सरो दक्षो विश्रामो विश्वदक्षिणः विस्तारः स्थावरस्थाणुः प्रमाणं बीजमव्ययम् अर्थो नर्थो महाकोशो महाभोगो महाधनः अनिर्विण्णः स्थविष्टो भूधर्मायूपो महामखः नक्षत्रनेमिर्नक्षत्री क्षमः क्षामः समीहनः यज्ञयुज्यो महेज्यश्च क्रतुः सत्रं सतां गतिः सर्वदर्शी विमुक्तात्मा सर्वज्ञो ज्ञानमुत्तमम् सुब्रतः सुमुखः सूक्ष्मः सुघोषः सुखदः सुहृत् मनोहरो जितक्रोधो वीरबाहुर्विदारणः स्वापनः स्ववसो वापि नैकात्मानैककर्मकृत् वत्सरो वत्सलो वत्सी रत्नगर्भो धनेश्वरः धर्मकुब्धर्मकृद्धर्मे सदसच्छरमच्छरम् अभिज्ञाता सहस्रांशुर्विधाता कृतलक्षणः गभस्तिनेमिः सत्त्वस्थः सिंहो भूत महेश्वरः आदिदेवो महादेवो देवेशो देववृद्गुरुः उत्तरो गोपतिर्गोप्ता ज्ञानगम्यः पुरातनः शरीरभृतभृद्भोक्ता कपीन्द्रो भूरि दक्षिणः सोमपो मृतयः सोमः पुरोज्यतपुरुषोत्तमः विनयो जयः सत्यसन्ध्यो दशार्हः सात्वतां पतिः जीवो विनयिता साक्षी मुकुन्दो मितविक्रमः अम्भो निधिरनन्तात्मा महोदधिशयोऽन्तकः अजो महार्हः स्वाभाव्यो जितामित्रः प्रमोदनः आनन्दो नन्दनो नन्दः सत्यधर्मा त्रिविक्रमः महर्षिः कपिलाचार्यः कृतज्ञो मेदनीपतिः त्रिपदस्त्रिदशाध्यक्षो महाशृङ्गः कृतान्तकृत् महावराहो गोविन्दः सुशेलः कनकाङ्गदे गुह्यो गभीरो गहनो गुप्तश्चक्रगदाधरः वेदः स्वाङ्गोजितः कृष्णो दृढः शङ्करशरणोच्युतः वरुणो वारुणो वृक्षः पुष्कराक्षो महामनः भगवान् भगः नन्दे वनमाली हलायुधः आदित्यो ज्योतिरादित्यः सहिष्णुर्गति सत्तमः सोधन्वाखण्डपरशोर्दारुणो द्रविणप्रदः दिविस्पृक् सर्वदृग्भ्यासो वाचस्पतिर्यो निजः त्रिसामासामगः साम निर्वाणम्भे गजम्बिकाक् सन्न्यासकृच्छमः शान्तो निष्ठा शान्ते परायणम् शुभाङ्गः शान्तिधः श्रेष्ठा कुमुदः कुवलेशयः गोहितो गोपतिर्गोप्ता वृषभाक्षो वृषप्रियः अनिवर्ते निवृत्तात्मा संक्षेप्ता क्षेमकृच्छिवः श्रीवत्सवच्छा श्रीवासः श्रीपतिः श्रीमतांवरः श्रीधः श्रीजः श्रीनिवासः श्रीनिधिः श्रीविभावनः श्रीधरः श्रीकरः श्रेयः श्रीमाल्लोकत्रयाश्रयः स्वच्छः स्वङ्गः सदानन्दो नन्दिर्ज्योतिर्गणेश्वरः विजेतात्मा विधेयात्मा चतकीर्तिश्छन्नसंशयः उदीर्णः सर्वतश्चक्षुर्निशा शाश्वतस्थिरः भूषयो भूषणो भूतिर्विशोकः शोकनाशनः अर्चिस्मानर्चितः कुम्भो विशुद्धात्मा विशोधनः अनिरुद्धप्रतिरथः प्रद्युम्नो मितविक्रमः कालनेमिनिहा वीरः सौरिः सौरजनेश्वरः त्रिलोकात्मा त्रिलोकेशः केशवः केशिः हरिः कामदेवः कामपालः कामीकान्तः कृतागमः अनिर्देश्य बभुर्विष्णुर्वीरो नन्दो धनञ्जयः ब्रह्मण्यो ब्रह्मकृद्ब्रह्मा ब्रह्मा ब्रह्मा विवर्धनः ब्रह्मा विद्ब्राह्मणो ब्राह्मे ब्राह्म्यज्ञो ब्राह्मणप्रियः महाक्रमो महाकर्मा महातेजा महोरगः महाक्रतुर्महायज्वा महायज्ञो महाहविः स्तभ्यः स्तवप्रियः स्तोत्रं स्तुतिः स्तोतारणप्रियः पूर्णः पूरयिता पुण्यः पुण्यकीर्तिरनामयः मनोजवस्तीर्थकरो वसुरेता वसुप्रदः वसुप्रदो वासुदेवो वसुर्वसुमनाहविः सद्गतिः सत्कृतिः सत्ता
सद्भूतिः सत्परायणः सूरसेनो यदुश्रेष्ठः सन्निवासः सुयामुनः भूतावासो वासुदेवः सर्वासु निलयो नरः दर्पः दर्पदो दृप्तो दुर्धरोऽथा पराजितः विश्वमूर्तिर्महामूर्तिर्दीप्तमूर्तिर्मूर्तिमान् अनेकमूर्तिरव्यक्तः सतमूर्तिः सदाननः एको नैकः सवाहकः किं यत्तत्पदमनुत्तमं लोकबन्धुर्लोकनाथो माधवो भक्तवत्सलः सुवर्णवर्णो हेमाङ्गो वराङ्गश्चन्दनाङ्गदे वीरः विषमः सौम्यो घृतासेरश्चलश्चलः अमानीमानदो मान्यो लोकस्वामी त्रिलोकधृक् सुमेधा मेधजो धन्यः सत्यमेधाधराधरः तेजो व्रसोद्धुतिधरः सर्वशस्त्रभृताम्बरः प्रग्रहो निग्रहो व्यग्रो नैकशृङ्गो गदाग्रजः चतुर्बाहोश्चतुर्भ्रूहश्चतुर्गतिः चतुरात्मा चतुर्भावश्चतुर्वेदा विदेकवात् समावर्तो निर्वृत्तात्मा दुर्जयो दुरतिक्रमः दुर्लभो दुर्गमो दुर्गो दुराभासो दुरारिः शुभाङ्गो लोकसारङ्गः सोतन्तोस्तन्तुवर्धनः इन्द्रकर्मा महाकर्मा कृतकर्मा कृतागमः उद्भवः सुन्दरः सुन्दो रत्ननाभः सुलोचनः अर्को वाजसनः शृङ्गी जयन्तः सर्वविजयी सुवर्णबिन्दुरक्षोभ्यः सर्वभागीश्वरेश्वरः महाह्रदो महागर्तो महाभूतो महानिधे कुमुदः कुन्दरः कुन्दः पर्जन्यः पावनो नीलः अमृतासोऽमृतवपुः सर्वज्ञः सर्वतोमुखः सुलभः सुब्रतः सिद्धः शत्रुजिच्छत्रुतापनः न्यग्रोधो दुम्बरो स्वस्थः चारोणान्ध्रनिषूदनः शास्त्रार्चिः सप्तजिह्वः सप्तैधा सप्तवाहनः अमूर्तिर्नघोचिन्त्यो भयकृतभयनाशनः अणुर्बृहत्कृशः स्थूलो गुणभृन्निर्गुणो महान् आधृतः स्वाधृतः स्वास्यः प्रागवंशो वंशवर्धनः भारकृत्कथितो योगी योगी सः सर्वकामदः आश्रमः श्रमणः क्षामः सुवर्णो वायुवाहनः धनुर्धरो धनुर्वेदो दण्डो दमयितादमः अपराजितः सर्वसहो नियन्ता नियमो यमः सत्त्ववान् सात्विकः सत्यसत्यधर्मपरायणः अभिप्रायः प्रियारहोरः प्रियकृत् प्रीतिवर्धनः विहाय सगतिर्ज्योतिः सुरुचिर्हुत्बुग्भिवो रविर्विरोचनः सूर्यः सविता रविलोचनः अनन्तो हुत्बुग्भोक्ता सुखदो नैकजोऽग्रजः अनिर्विण्णः सदामर्षि लोकाधिष्ठानमद्भुतः सनातनतमः कपिलः कपिरप्ययः स्वस्तिदः स्वस्तिकृत् स्वस्ति स्वस्ति भुक् स्वस्ति दक्षिणः औरान्द्रः कुण्डले चक्रे विक्रमोर्जितशासनः शब्दातिगः शब्दसः शिशिरः सर्वरेकरः अक्रूरः पेशलो दक्षो दक्षिणः क्षमिणाम्बरः विद्वत्तमो वेतभयः पुण्यश्रवणकीर्तनः उत्तारणो दुष्कृतिः पुण्यो दुःस्वप्ननाशनः वीरः रक्षणः सन्तो जीवनः पर्यवस्थितः अनन्तरूपो नन्त्रश्रेज्जितमन्युर्भयापः चतुर्रस्त्रो गभीरात्मा विदिशो व्यादिशो दिशः अनादि भूर्भुवो लक्ष्मीः सोवीरो रुचिराङ्गदः जननो जनजन्मादि भीर्मो भीम पराक्रमः आधारनिलयो धाता पुष्पः स प्रजागरः ऊर्ध्वगः सत्पथाचारः प्राणदः प्रणवः पळः प्रमाणं प्राणनिलयः प्राणभृत् प्राणजीवनः तत्त्वं तत्त्वविदेकात्मा जन्म मृत्युज्जरातिगः भूर्भुवः स्वस्तरुस्तारः सविता प्रपितामहः यज्ञो यज्ञपतिर्यज्वा यज्ञाङ्गो यज्ञवाहनः यज्ञभृद्यज्ञकृद्यज्ञे यज्ञभोग यज्ञसाधनः यज्ञान्तकृतज्ञगुह्य मन्नमन्नाद एव च आत्मयोनिः स्वयं जातो वैखानः सामगायनः देवकी नन्दनः सृष्टा क्षितेशः पापनाशनः
शङ्खभृन्नन्दके चक्रे सार्गधन्वा गदाधरः रथाङ्गपाणे रक्षोभ्यः सर्वप्राहुरणाद्युधः ॐ सर्वप्राहुरणायुध ॐ नमः इतेदं कीर्तनीयस्य केशवस्य महात्मनः नाम्नां सहस्रं दिव्या नामशेषेण प्रकीर्तितं या इदं शृणोया नित्यं यश्चापि परिकीर्तयेत् न शुभं प्राप्नुयात् किञ्चित् सौमुत्रेह च मानवः वेदान्तगो ब्राह्मणः स्यात् क्षत्रियो विजयी भवेत् वैश्यो धनसमृद्ध्यः स्याच्छूद्रा सुखमाप्नुयात् धर्मार्थी प्राप्नुयात् धर्ममर्थार्थी चार्थमाप्नुयात् कामान् वाप्नुयात् कामीं प्रजार्थी प्राप्नुयात् प्रजां भक्तिमान्या सदोत्थाय शुचिस्तद्गतमानसः शास्त्रं वासुदेवस्य नाम्नामेतत् प्रकीर्तयेत् यशः प्राप्नोति विपुलं ज्ञातिप्रधान्यमेव च अचलां श्रियमाप्नोति श्रेयः प्राप्नोत्यनुत्तमं नाभयं क्वचिदाप्नोति वीर्यं तेजस्विन्दते भवत्यरोगोदितिमान् बला रूपगुणान्वितः रोगार्तो मुच्यते रोगात् बद्धो मुच्येत बन्धनात् भयान्मुच्येत भीतस्थो मुच्येतापन्न आपदः दुर्गाण्डतिरत्यासु पुरुषः पुरुषोत्तमं स्तुवन्नाम सहस्रेण नित्यं भक्ति समन्वितः वासुदेवाश्रयो मर्त्यो वासुदेवः परायणः सर्वपाप विशुद्धात्मा जाति ब्रह्मा सनातनं न वासुदेव भक्तानां मशुभं विद्यते क्वचित् जन्म मृत्यु जरा व्याधि भयं नैवोपजायते एवं स्तवमध्येयानः श्रद्धा भक्ति समन्वितः युज्येतात्मसुखच्छान्ति सेधते स्मृतिकीर्तिभिः न क्रोधो न च मात्सर्यं न लोभो न शुभामतिः भवन्ति कृतपुण्यानां भक्तानां पुरुषोत्तमे द्यौः सा चन्द्रार्कनक्षत्रा खं दिशो भोर्महोदधे वासुदेवस्य वीर्येण विधृतीतानि महात्मनः ससुरासुरगन्धर्वं क्षयच्छोर्गराक्षसं जगद्वसे वर्ततेदं कृष्णस्य सचराचरम् इन्द्रियाणि मनोबुद्धे सत्त्वं तेजो बलं धृतिः वासुदेवात्मकान्याहो क्षेत्रं क्षेत्रज्ञ एव च सर्वागमानामाचारः प्रथमं परिकल्पते आचारप्रभवो धर्मो धर्मस्य प्रभुरच्युतः ऋषयः पितरो देवा महाभूतानि धातवः जङ्गमा जङ्गमं चेदं जगन्नारायणोद्भवम् योगो ज्ञानं तथा सांख्यं विद्या शिल्पादिकर्म च वेदाः शास्त्राणि विज्ञानमेतत्सर्वं जनार्दनात् एको विष्णुर्महद्भूतं पृथग्भूतान्यनेकशः त्रिलोकान् व्याप्य भूतात्मा भुक्ते विश्वभुगव्ययः एवं स्तवं भगवतो विष्णुर्व्यासेन कीर्तितं पठेद्य इच्छेद पुरुषः श्रेयः प्राप्तुं सुखानि च विश्वेश्वरमजं देवं जगतः प्रभवाप्ययं भजन्ते ये पुष्कराक्षं न ते यान्ते पराभवं न ते यान्ते पराभवम् ॐ तत्सद् इति श्रीमहाभारते शतसाहस्र्यां संहितायां वैशिक्यामानुशासननिके पर्वणि भीष्मयुधिष्ठिरसंवादे श्रीविष्णोर्दिव्यसहस्रनामस्तोत्रम् इति श्रीविष्णुसहस्रनामस्तोत्रं सम्पूर्णम् हरिः ॐ तत्सत् ॐ सशङ्खचक्रं सकरेटकुण्डलं सपेतवस्त्रं सरसेरुहेक्षणं सहारवक्षस्थलकौस्तुभश्रियं नमामि विष्णुं शिरसा चतुर्भुजम् ॐ इदं विष्णवे नमः श्रीलक्ष्मीनारायणाभ्यां नमो नमः।